सर्वेभ्यो नमो नमः। आज मैं लघु सिद्धांत कौमुदी के पंच संधि तक कंठस्थ पाठ सुनाने जा रहा हूँ। श्री गणेशाय नमः। लघु सिद्धांत कौमुदी। नत्वा सरस्वतीं देवीं शुद्धां गुरुण्यां करोम्यहं पाणिनीय प्रवेशाय लघु सिद्धांत कौमुदीम्। अथ संज्ञा प्रकरणम्। अयुड ऋल ऋक एयोंग अयौच हयवरट लड़ यम गणनम झभई घटदश जब गडदश खफ चठत चटतौ कपय शशर हल इति माहेश्वराणि सूत्राणि राजसंज्ञार्थानि येषामन्त्या इतः हकारादिष्वकार उच्चारणार्थः लड़ मध्ये त्वित्संज्ञकः हलन्त्यम् उपदेशेन्त्यं हलित् स्यात् उपदेश आद्योच्चारणम्। सूत्रेष्वदृष्टं पदं सूत्रान्तरादनुवर्तनीयं सर्वत्र। अदर्शनं लोपः प्रसक्तस्य दर्शनं लोपसंज्ञं स्यात् तस्य लोपः तस्येतो लोपः स्यात्। णादयोडाद्यर्थाः आदिरन्त्येन सहेता अन्त्येनेता सहित आदिर्मध्यगानां स्वसजा संज्ञा स्यात्। यथा ऋति आ ई उ वर्णानां संज्ञा एवमच हल अलित्यादयः। ऊकालो झ्रस्व दीर्घप्लुतः उश्च ऊश्च ऊश्च वह वाम काल इव कालो यस्य सोच क्रमाध्रस्व दीर्घप्लुत संज्ञा स्यात्। सा प्रत्येक उदात्तादिभेदेन त्रिधा। उच्चैरुदात्तः नीचैरनुदात्तः समाहारः सरितः। सा नवविधोऽपि प्रत्येकमनुनासिकत्वाननुनासिकत्वाभ्यां द्विधा। मुखनासिका वचनोनुनासिकः मुखसहितनासिकयोच्चार्यमाणो वर्णोनुनासिक संज्ञा स्यात्। तदित्थम् आ ई उ रि येषां वर्णानां प्रत्येकमष्टादश भेदाः। लृवर्णस् द्वादश तस्य दीर्घाभावात् एचामपि द्वादश तेषां ह्रस्वाभावात्। तुल्यास्य प्रयत्नं सवर्णम् तालवादिस्थानमाभ्यन्तर प्रयत्नश्चेत्येतद्द्वयं यस्य येन तुल्यं तन्मिथः सवर्णसंज्ञं स्यात्। ऋ लृ वर्णयोर्मिथः सावर्ण्यं वाच्यम्। अकुः विसर्जनीयानां कण्ठः इचुयशानां तालु ऋटुरसाणां मूर्धा लितुलसानां दन्ताः उपूपधमानीयनामोष्ठौ यमगणनानां नासिका च। एदैतोः कण्ठतालु ओदौतोः कण्ठोष्ठं वकारस्य दन्तोष्ठं जिह्वामूलीयस्य जिह्वामूलं नासिकानुस्वारस्य यत्नो द्विधा आभ्यन्तरो बाह्यश्च। आद्यः पंचधा स्पृष्टे सद् विवृत् संवृत् भेदात्। तत्र स्पृष्टं प्रयत्नं स्पर्शानाम् ईषत् स्पृष्टमन्तस्थानां ईषद् विवृतम् ऊष्मणां विवृतं स्वराणां ह्रस्वस्य वर्णस्य प्रयोगे संवृतं। प्रक्रियादशायां तु विवृतमेव। बाह्यप्रयत्नस्त्वेकादशधा। विवारः संवारः श्वासो नादो घोषो अघोषो अल्पप्राणो महाप्राणुदात्तोनुदात्तः स्वरितश्चेति। खरो विवारा श्वासा अघोषाश्च हसः संवारा नादाघोषाश्च। वर्गाणां प्रथम तृतीय पंचमा यडश्चाल्पप्राणाः। वर्गाणां द्वितीय चतुर्थो स्वलस्य महाप्राणाः। कादयो मावसानाः स्पर्शाः यडोन्तस्थाः शल ऊष्माणः अचः स्वराः। अहका अहखा इति खाभ्यां प्रागर्ध विसर्ग सदृशो जिह्वामूलीयः। अहप अहफा इति पफाभ्यां प्रागर्ध विसर्ग सदृश उपधमानीयः। अंगः इति च परावनुस्वार विसर्गौ। अडुदित सवर्णस्य च प्रत्ययः अविधीयमानो डुदिच्च सवर्णस्य संज्ञा स्यात्। अत्रैवाड् परेण ढकारेण कुचुटुतुपु एते उदितः। तदेवम् आ इत्यष्टादशानां संज्ञा। तथेकारोकारौ ऋकारस्त्रिंशतः एवं ऋकारोऽपि एचो द्वादशानाम्। अनुनासिकानुनासिक भेदेन यवला द्विधा। तेनाननुनासिकास्ते द्वयोर्द्वयोः संज्ञाः। परः सन्निकर्षः संहिता वर्णानामतिसहितः सन्निधिः संहिता संज्ञा स्यात्। हलोरन्तराः संयोगः अचिभिरभ्यभिता हलः संयोग संज्ञा स्युः। संयोगा सुप्तिगन्तं पदं सुबन्तं तिगन्तं च पदसंज्ञं स्यात् इति संज्ञा प्रकरणम्। अथाच संधिः इको यडचि एकः स्थाने यड स्यादचि संहितायां विषये शुधि उपास्य इति स्थिते। तस्मिन्निति निर्दिष्टे पूर्वस्य सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेणाव्यवहितस्य पूर्वस्य बोध्यं स्थानेन्तरतमः प्रसंगे सति सदृशतम आदेशः स्यात्। सुधय उपास्य इति जाते। अनचि च अचः परस्य रोद्वेवास्तो न त्वचि इति धकारस्य द्वितीयं सुधधय उपास्य इति जाते। झलां झसि स्पष्टम् इति पूर्वधकारस्य दकारः संयोगान्तस्य लोपः। संयोगान्तं यत् पदं तदन्तस्य लोपः स्यात्। अलोन्त्यस्य षष्ठे निर्दिष्टोन्त्यस्याल् आदेशः स्यात् इति यलोपे प्राप्ते
यडः प्रतिषेधो वाच्यः शुद्ध्युपास्यः मध्वरे धातृंशः लाकृतिः एचो यवा यावः एचाक्रमादय अव आय आव एते स्थिरचि यथा संख्यमनुदेशः समानां समसंबंधी विधिर्यथा संख्यं स्यात् हरये विष्णवे नायकः पावकः वान्तो युक् प्रत्यये यकारादौ प्रत्यये परे ओदौ तौ रव आव एतौ स्तः गव्यं नाव्यम् अध्वपरिमाणे च गव्यूतिः अदेङ्गुणः अत् एङ् च गुणसंज्ञा स्यात् तपरस्तत्कालस्य तः परो यस्मात् सा च तात्परश्चोच्चार्यमाणसमकालस्यैव संज्ञा स्यात् आद्गुणः अवर्णादचि परे पूर्वपर्योरेको गुण आदेशः स्यात् उपेन्द्रः गङ्गोदकम् उपदेशे जनुनासिकित् उपदेशेनुनासिकोदित संज्ञा स्यात् प्रतिज्ञानुनासिक्याः पाणनीयाः लडसूत्रस्थावर्णेन सहोच्चार्यमाणो रेफोरलयोः संज्ञाः उरणरपरः रि इति त्रिंशतः संज्ञेत्युक्तं तत्स्थाने योडसारपरः सन्निव प्रवर्तते कृष्णर्धे तवलकारः लोपः साकल्यस्य अवर्णपूर्वयोः पदान्तयोर्योर्लोपो वासि परे पूर्वत्रासिद्धं सपादसप्ताध्यायीं प्रति त्रिपाद्यसिद्धा त्रिपाद्यामपि पूर्वं प्रतिपरं शास्त्रमसिद्धं विष्णु हरिः विष्णुः विष्णविः वृद्धिरादैच आदैच वृद्धिसंज्ञा स्यात् वृद्धिरेचि आदैच परे वृद्धिरेकादेशः स्यात् गुणापवादः कृष्णैकत्वं गङ्गौघादेवैश्वर्यं कृष्णौत्कण्ठ्यम् एत्येधत्युत्सु अवर्णादेजाद्योरेत्येधत्यो रूढि च परे वृद्धिरेकादेशः स्यात् उपैति उपैधते पृष्ठौहा एजाद्योः किम् उपेतः मा भवान् प्रेधिधत् अक्षादोहिन्याम् उपसंख्यानम् अक्षौहिणीसेन प्रादुहो ढोढ्ये शैष्येषु प्रौहा प्रौढा प्रौढी प्रैषः प्रैष्यः ऋते च तृतीयसमासे सुखे नृतः सुखार्थः तृतीयेति किं परमर्थः प्रवत्सतरकम्बलवसनार्धसानां ऋणे प्रारणं वत्सतरारणम् इत्यादि उपसर्गाः क्रियायोगे प्रादयः क्रियायोगे उपसर्गसंज्ञाः स्युः प्रापरा अप सम अनु अव निस निर दुस दुर वि आंग नि अधि अपि अतिसु उत अभि प्रति परि उप एते प्रादयः भूवादयो धातवः क्रियावाचिनो भवादयो धातु संज्ञाः स्युः उपसर्गाद्रिति धातौ अवर्णान्तादुपसर्गाद्रिकारादौ धातौ परे वृद्धिरेकादेशः स्यात् प्रार्थ्यति एङ्गि पर रूपम् आदुपसर्गादेङ्गातौ धातौ पर रूप में का देशः स्यात् प्रेजिते उपोषति अचोन्त्यादिति अचाम मध्ये योन अचोन्त्यादिति अचाम मध्ये योन्त्यः सा आदिर्यस तट्टिसंज्ञं स्यात् शकन्ध्वादिषु पर रूपं वाच्यं तच्चिटे सकन्धु करकन्धुः मनीषा आकृतिगणोऽयं मार्तण्डः ओमांगोश्च ओमि आंगिचात् परे पर रूप में एकादेशः स्यात् शिवायों नमः शिव एहि अन्तादिवच्च योयमेकादेशः सा पूर्वस्यान्त्वत्परस्यादिवत् शिवेहि अकः सवर्णे दीर्घः अकः सवर्णे च परे पूर्वपर्योर्दीर्घ एकादेशः स्यात् दैत्यारिः श्रीशः विष्णुदयः होत्रीकारः एङ्गः पदान्तादति पदान्तादेङ्गोति परे पूर्वरूप में एकादेशः स्यात् हरेव विष्णोव सर्वत्र विभाषा गोः लोके वेदे चैङन्तस्य प्रतिभावः पदान्ते गो अग्रम गोग्रम एङन्तस्य किं चित्रग्वग्रम पदान्ते किं गोः अनेकास्य सर्वस्य इति प्राप्ते गिच्च गिदनेकालप्यन्तस्यैव स्यात् अवङ्स्फोटायनस्य पदान्ते एङन्तस्य गोर्वं वाचि गवाग्रम गोग्रम पदान्ते किं गवि इंद्रे च गौर्वं स्यादिन्द्रे गवेन्द्रः दूराद्धूते च दूरात् संबोधने वाक्यस्य टेः प्लुतो वा प्लुत् प्रगृह्य अचि नित्यम् एते च प्रकृत्या स्युः आगच्छ कृष्णा अत्र गौश्चरति ईदूदे द्विवचनं प्रगृह्यम् ईदूदे दन्तं द्विवचनं प्रगृह्य संज्ञं स्यात् हरि एतौ विष्णु इमौ गंगे अमु अदसोमात् अस्मात् परा विदूतो प्रगृह्यौ अस्तः अमी ईसा रामकृष्णावमु आसाते मात् किम् अमुकेत्र चादयो सत्त्वे अद्रव्यार्थाश्चादयो निपाताः स्युः प्रादयः एतेऽपि तथा निपात एका जनाङ् एकोश निपात आङ्वर्जः प्रगृह्यः स्यात् इ इन्द्रः उ उमेशः वाक्यस्मरणयोर्गित् आ एवं नु मन्यसे आ एवं किल तत् अन्यत्र गित् आ ईश दूषणम् ओषणम् आद ओदन्तो निपाता प्रगृह्य स्यात् अहो ईशाः संबुद्धौ साकल्यस्य तावनार्से
संबुद्धिनिमित्तक ओकारो अप्रगृह्यो वैदिके इतो परे विष्णो इति विष्ण इति विष्णविति मय उयो वो वा मयः परस उयो वो वाचि किं वुक्तं किम उक्तम् इको सवर्णे शाकल्यस्य ह्रस्वस्य पदान्ता इको ह्रस्वा वा सुरसवर्णे चि ह्रस्वविधि सामर्थ्यान्न स्वरसन्धि चक्री अत्र चक्र्यत्र पदान्ता इति किं गौर्यौ अचोर्हाभ्यां द्वे अचः पराभ्यां रेफकाराभ्यां परस्य रो द्वे वास्तः गौर्यौ न समासे वाप्यस्वः ऋत्यकः ऋतिपरे पदान्ता अकः प्राग्वद्वा ब्रह्मर्षिः ब्रह्मर्षिः इत्यत्सन्धिः अथ हल संधिः स्तोश्चुनश्चुः सकारतवर्गयोः सकारचवर्गाभ्यां योगेशचकारचवर्गौ स्तः रामश्चेते रामश्चिनोति सच्चित् सार्गिञ्जय शात् परस्य तवर्गस्य चित्तं न स्यात् विष्णः प्रश्नः ष्टुनाष्टुः स्तोष्टुना योगेष्टुः स्यात् रामषष्ठः रामष्टीक्ते पेष्टा तट्टीका चक्रिण्ढौक्षे न पदान्ताट्टोर्नाम पदान्ताट्टवर्गात् परस्यानामः स्तोष्टुर्न स्यात् स्तोष्टुर्न स्यात् षट्सन्तः षट्ते पदान्तात् किम् ईट्टे टोः किं सर्पिष्टमम् अनाम्नवति नगरीणामिति वाच्यं शरणां शरणवतिः शरणगर्यः तोहसि न ष्टुत्वं संषष्ठः झलां जसोन्ते पदान्ते झलां जशः स्युः वागीसः यरोनुनासिकेनुनासिको वा यरः पदान्तस्यानुनासिके परेनुनासिको वा स्यात् एतन्मुरारिः प्रत्यये भाषायां नित्यं तन्मात्रं चिन्मयं तोर्लि तवर्गस्य लकारे परे परसवर्णः तल्लयः विद्वान् लिखति नस्यानुनासिको लः उदः स्थास्तम्भोः पूर्वस्य उदः परेयोः स्थास्तम्भोः पूर्वसवर्णः तस्मादित्युत्तरस्य पंचमी निर्देशन क्रियमाणं कार्यं वर्णान्तरेणाव्यवहितस्य परस्य ज्ञेयम् आदेः परस्य यद्विहितं तत्तस्यादेर्बोध्यम् इति सस्यथः झरो झरि सवर्णे हलः परस झरो वा लोपः सवर्णे झरि खरि परे झलां चरः स्युः इत्युदो दस्यथः उत्थानम् उत्तम्भनं झयोः नतरस्यां झयः परस्य वा पूर्वसवर्णः नादस्य घोषस्य संवारस्य महाप्राणस्य तादृशो वर्गचतुर्थः षष्ठोटि तादृशो वर्गचतुर्थः वाघरिः षष्ठोटि झयः परस्य षष्ठो आटि तदशिव इत्यत्र दस्युत्वेन जकारे कृते खरि चेत् जकारस्य चकारः तच्छिवः तच्छिवः छत्वममीति वाच्यं तच्छ्लोकेन मोनुस्वारः मान्तस्य पदस्यानुस्वारो हरिं वन्दे नश्चापदान्तस्य झलि नस्य मस्य च पदान्तस्य झल्यनुस्वारः यशांसि आक्रंसते झलि किं मन्यते अनुस्वारस्य परसवर्णः स्पष्टं शान्तः वापदान्तस्य त्वं करोसि मो राजसमः क्वौ क्विबन्ते राजतौ परे समो मस्य मा एव स्यात् सम्राट् हेमपरे वा मपरे हकारे परे मस्य मो वा किं हुमलयति यवलपरे यवला वा किं ह्यः किं हलयति किल ह्लादयति किं ह्लादयति न परे हकारे परे मस्य नो वा किं हनुते आद्यन्तौ टकितौ टित्कितो यस्योक्तो तस्य क्रमादाद्यन्तावयवौ स्तः चयो गडोः कुक्टुक् सरि वास्तः चयो द्वितीयाः सरि पौष्करसादेरिति वाच्यं प्राङ्षष्ठः प्राङ्षष्ठः सुगडषष्ठः ढासी धुट् डात् परस्य सस्य धुड्वा षट्सन्तः नश्च नान्तात् परस्य धुड्वा सनत्सः संसः शीतुक् पदान्तस्य नस्य से परे तुग्वा सैच्छम्भु गमो ह्रस्वादचि गमो नित्यं ह्रस्वात् परो योगं तदन्तं यत्पदं तस्मात् परस्याचो गमुट्प्रत्यङ्गात्मा सुगर्णेशः सन्नच्युतः समः सुटि समोरुः सुटि अत्रानुनासिकः पूर्वस्य तु वा अत्र रूप्रकरणे रोः पूर्वस्यानुनासिको वा अनुनासिकात् परोनुस्वारः अनुनासिकं विहाय रोः पूर्वस्मात् परोनुस्वारागमः खर्वसानयोर्षजनीयः खरि अवसाने च पदान्तस्य रेफस्य विसर्गः सम्पुङ्कानां सुवक्तव्यः संस्कर्ता पुमाखय्यं परे
अम्परे खै पुमोरुः पुंसकोकिलः पुंसकोकिलः नश्छव्य प्रशान अम्परे छविनान्तस्य पदस्य रुः न तु प्रशान शब्दस्य विसर्जनीयथसा खरि चक्रिंस्त्रायस चक्रिंस्त्रायस्व अप्रशान किं प्रशान तनोति पदस्येति किं हन्ति नृन् प्रे नृनित्यस्रुवापे कुपुओः अहका अहपौ च कवर्गे पवर्गे च विसर्गस्य अहका अहपौस्तः चाद् विसर्गः नृम् अह पाहि नृमः पाहि नृन् अह पाहि नृमः पाहि नृन् पाहि तस्य परमां मृडितं द्विरुक्तस्य परमां मृडितं स्यात् कानां मृडिते कान्नकारस्य स्यादा मृडिते कांस्कान् कांस्कान् छे च ह्रस्वस्य छेतु शिवच्छाया पदान्ताद्वा दीर्घात् पदान्ताक्षे परे तुग्वा लक्ष्मीच्छाया लक्ष्मीछाया इति हल संधिः अथ विसर्ग संधिः विसर्जनीयस्य सः खरि विष्णुस्त्राता वा सरि सरि विसर्गस्य विसर्गो वा हरिष्येते हरिष्येते ससजुषोरुः पदान्तस्य सस्य सजुषश्च रुः स्यात् अतोरोरप्लुतादप्लुते अप्लुतादतः परस्य रोरुः स्यादप्लुतेति शिवोर्च्यः हर्षजा तथा शिवो वन्द्यः भो भगो अघो अपूर्वस्य योऽसि एतत्पूर्वस्य रोर्यादेशोऽसि देवा इहि देवा इहि भोस् भगोस् अघोस् इति शान्ता निपाताः तेषां रोरत्वे कृते हरि सर्वेषां भो भगो अघो अपूर्वस्य यस्य लोपः स्याद्धलि भो देवाः भगो नमस्ते अघो याहि रो सुपि अह्नो रेफादेशो न तु सुपि अहरः अहर्गणः रोरि रेफस्य रेफे परे लोपः ढ्रलोपे पूर्वस्य दीर्घोढः ढरेफयोर्लोपनिमित्तयोः पूर्वस्याडो दीर्घः पुनारम्ते हरिरम्यः शम्भुरास्ते अडः किं त्रिढः वृढः मनसरथ इत्यत्रत्वे कृते हसि चेत्युत्वे रोरीति लोपे च प्राप्ते विप्रतिषेधे परं कार्यं तुल्यबलविरोधे परं कार्यं स्यात् इति लोपे प्राप्ते पूर्वत्रासिद्धमिति रोरीत्यसिद्धत्वादुत्तमेव मनोरथः एतत्तदोः लोपो कोर्णे समासे हलि अककारयोरेतत्तदोर्यः सुस्तस्य लोपो हलि न तु नै समासे एष विष्णुः स शम्भुः अकोः किम् एषुको रुद्रः अनै समासे किम् असः शिवः हलि किम् एषोऽत्र शोचिलोपे चेत्पादपूर्णं सा इत्यस्य सोर्लोपः स्यादपादश्चेल्लोपे सत्येव पूर्येत् सेमामविड्ढि प्रभृतिं शैष दाशरथी रामः इति विसर्गसन्धिः इति पंचसन्धिप्रकरणम्। यदि कंठस्थ पाठ में आपको कोई भी त्रुटि लगी हो तो कृपया कमेंट बॉक्स में जाके संकेत दें। धन्यवाद। सर्वेभ्यो नमो नमः।